पञ्चविंशतितमोऽध्यायः। शौनक उवाच। कपिलस्तत्त्वसङ्ख्याता भगवानात्ममायया जातस्वयम् अजः साक्षात् आत्मप्रज्ञपत्नये नृणां न ह्यस्य वर्ष्मणः पुंसां वरिन्म सर्वयोगिनां विश्रुतौ श्रुतदेवस्य भूरि तृप्यन्ति मे सबकां यद्यद्विदते भगवान् स्वच्छन्दात्मात्ममायया तानि मे श्रद्दधानस्य कीर्तन्यान्यनुकीर्तय। सूत उवाच। द्वैपायनः सकस्त्वेवं मैत्रेयो भगवांस्तदा प्रादेहेदं विदुरं प्रीद अन्वीषिक्यां प्रचोदितः। मैत्रेय उवाच। पितरि प्रस्थितेरण्यं माधुप्रियचिकीर्षया तस्मिन् बिन्दुसरे वात्सीत् भगवान् कपिलः किल तमासीनम् अकर्माणं तत्त्वमार्गादरदर्शनं स्वसुदं देवहूत्याः दातु संस्मरति वचः। देवहूतिरुवाच। निर्विण्णा नितरां भूमन् हसन्दिन्द्रियदर्शनात् येन सम्भाव्यमानेन प्रपन्नान्दं तमप्रभो तस्य त्वं तमसोन्दस्य दुष्पारस्याद्य पौरगं सच्चक्षुर्जन्मनान्मन्दे लब्धं मे त्वदनुग्रहात् य आद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमस्सान्दस्य चक्षुसूर्य इवोदितः अदमे देव सम्मोहम् अपाक्रष्टुं त्वमर्हसि योऽवग्रहोऽहं ममेतीत्यं तस्मिन् योजितस्त्वया तं त्वागदाहं शरणं शरण्यं स्वभृत्यः संसारतरो कुठारं जिज्ञासकाहं प्रकृते पुरुषस्य नमामि सद्धर्मविदां वरिष्ठं। मैत्रेय उवाच। इति स्वमाधुर्निरवध्यमीप्सितं निशम्य पुंसाम् अपवर्गवर्धनं धियाभिनन्द्यात्मवदां सतां गतिर्बभाष ईशल्स्मिदशोभिताननः। श्रीभगवानुवाच। योग आध्यात्मिक पुंसां मदो निःश्रेयसाय मे अत्यन्तोपरतित्यत्र दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यमवोजं पुराणके ऋषीणां श्रोतुकामानं योगं सर्वाङ्गनैपुणं चेदखल्वस्य बन्धाय मुक्तये चात्मनो मदं गुणेषु सक्तं बन्धाय रदं वा पुंसि मुक्तये अहं ममम् अभिमानोधैः कामलोभादिभिर्बलैः वीतं यदा मनःशुद्धं दुःखम् असुखं समं तदा पुरुष आत्मानं केवलं प्रकृते परं निरन्तरं स्वयं ज्योतिरिणमानं वकण्ठितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्युत्यदासीनं प्रकृतिं च हतौजसं न युज्यमानया भक्त्या भगवत्यखिलात्मनि सदृशोऽस्ति शिवस्पन्द योगिनां ब्रह्मसिद्धये प्रसङ्गमजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृदो मोक्षद्वारम् अपावृतं तिदिक्षवकारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवशान्ताः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढां मल्कृते त्यक्तकर्माण त्यक्त्यक्स्वजनबान्धवाः मदाश्रया कदा मृष्टाः शृण्वन्ति कथयन्ति च तवन्ति विविधास्तावा नैतात्मगतचेतसः त एदसाधवः साध्वी सर्वसङ्गविवर्जिताः सङ्गस्तेष्वदते पार्थ्य सङ्गदोषकराखिते सदा प्रसङ्गान् मम वीर्यसंविदो भवन्ति हृत्कर्णरसायना कदाः तज्जोषणादाश्वप वर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति भक्त्या पुमाञ्जातविराग ऐन्द्रिया दृष्टश्रुतान्मद्रच्चनानुचिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्तो यदिष्यते यजुभिर्योगमार्गैः असेवयायं प्रकृतेर्गुणानां ज्ञानेन वैराग्यविजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानि मिहावरुन्धे। देवहूतिरुवाच।
काचित्त्वय्युच्चिता भक्तिः कीदृशी मम गोचरा यया पदं ते निर्वाणम् अञ्जसान्वाष्णवाहहं यो योगो भगवद्बाणो निर्वाणात्मस्त्वयोदिदः कीदृशः कदि चान्यानि यदस्त्वत्वावबोधनं तन्दे तन्मे जाहीहि यदाहं मन्ददीर्हरे सुखं बुद्ध्येय दुर्बोधं योषा भगवदनुग्रहात् मैत्रेय उवाच विदित्वार्थं कपिलो माधुरिद्धं जातस्नेहो यत्र त्वद्वाभिजातक तत्त्वान्नायं यत् प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिविधानयोगं श्रीभगवानुवाच देवानां गुणलिङ्गानाम् अनुश्रविककर्मणां सत्त्व एवैकमनसो वृत्तिस्वाभाविकी तु या अनिमित्ता भागवती भक्तिसिद्धेर्गरीयसी जरयत्याशु या कोशं निगीर्णं मनलो यथा नैकात्मनां मे स्पृहन्ति केचित् मत्तन्मापादसेवाभिरदामदीघाः ये न्योन्यतो भागवता प्रजस्य सभाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिराणम्ब्यछन्दक प्रसन्नवक्त्रारुणलोचनानि रूपाणि दिव्यानि वरप्रदानि सागं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीया वयवैदूरता विहाय सहसेक्षितावमुसूक्तैः हृदात्मनो हृदप्राणांश्च भक्ति अनिश्चितो मे गणिमणिं प्रयुक्ते अधो विभूतिं मम माया विनस्ताम् ऐश्वर्यमष्टां गमनुप्रवृत्तिं श्रियं भागवतीं यो स्पृहयन्ति भद्रां पर्यस्य मे सेष्णुवदेतु लोके न कर्हि चिन्मत्परशान्तरूपे नङ्क्षन्ति नो मे निमिषो लेढिहेदिः येषामकं प्रिय आत्मसुतश्च सखा गुरु सुहृदो दैवमिष्टम् इमं लोकं तदैवाम् अमुत्मानुभयानिनम् आत्मानयमयूचे चेक ये रायः पशवो गृहाः विसृज्य सर्वानन्यांश्च मामेवं विश्वतो मुखं भजन्त्यनन्यया भक्त्या तान् मृत्योरधिपारये न्यान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयाद्वादिवातोऽयं सूर्यः सप्तति मद्भयात् वर्षतीन्द्रो दहत्यग्निर्मृत्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविशन्त्यः कुतो भयम् एतावानेव लोकेऽस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलोयोप्याख्याने पञ्चविंशततमोऽध्यायः। श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।